पुरुषसूक्त हरि ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्तातिष्ठशाङ्गुलं पुरुष एव सर्वयद्भूतं यच्च भव्यम् उतामृतत्वशेषानो यदेनातिरोहति एतावानस्य महिमात्तो जायाश्च पुरुषः पादोस्य विश्वभूतानि त्रिपादस्यामृद्दिवि त्रिपादूर्ध्व उदेत् पुरुषः पादोस्यः भवत्पुनः ततो विश्वव्यत्क्रामत शासनानश्ने अभि तस्माद्विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्छत् पश्चात् भूमि मथो पुरः यत्पुरुषेण हविषा देवा यज्ञं तन्वतः वसन्तो अस्यासि दाज्यं ग्रीष्म इष्म शरद्धं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्त साध्या ऋषश्चये तस्मात् ज्ञात् सर्वभूत संभृतं वृषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्चये तस्माद्यज्ञात् सर्वभूत रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यजुस्तस्माद् जायत तस्माद्दश्वा अजायन्त एके चोभयादतः गावः जज्ञिरे तस्माच्चाता अजावयः यत्पुरुषं व्यदधु कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु कौ उरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदसेद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो दातश्चक्षुः सूर्यो अजायत मुखादीन्द्राग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं श्रीष्णोघौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोतात् तथा लोका अकल्पयन् सप्तास्यासनपरिधय स्त्रीः सप्तः समिधः कृताः देवा यद्यज्ञं तत्त्वानाम् अपदनन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन तेहनाकं महिमान् सचन्त यत्र पूर्वे साध्याः सन्ति देवाः फलश्रुतिः हरि ओं अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूलहमस्य पासुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत् यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सुखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवि चक्षुरा ततं तद्विप्रासो विपन्यो जागृवास समिन्दते विष्णोर्यत् परमं पदम्।